त्वमेव चातकाधार इति केषां न गोचरः किमम्भोदवरास्माकं कार्पण्योक्तिं प्रतीक्षसे। सर्वेभ्यः प्रणतयः। अस्य पद्यस्य पदच्छेदं पश्यामः। त्वम् एव चातकाधारः असि इति केषां न गोचरः किम् अम्भोदवर अस्माकं कार्पण्योक्तिं प्रतीक्षसे। अत्र कविः अम्भोदेन सह संवादं कुर्वन् अस्ति। अम्भोदः इत्युक्ते मेघः। अम्भोर्णस्तोयपानीय इति कोशे वर्तते। अम्भः ददाति इति अम्भोदः। मेघः जलं ददाति, अतः जलदः इत्यपि उच्यते। अम्भोदवर इति संबोधनं करोति। वर इत्युक्ते अत्र श्रेष्ठः इत्यर्थः। वरः इत्युक्ते श्रेष्ठः। अम्भोदवर इति संबोधनाविभक्तौ वर्तते। सः पृच्छति, प्रश्नं करोति, त्वम् एव चातकाधारः असि। त्वम् एव असि। कीदृशः असि? चातकाधारः, चातकानाम् आधारः। चातकपक्षिणः सर्वदा वर्षाजलमेव पिबन्ति। भूमौ विद्यमानं जलं ते न पिबन्ति। कोशे धार्वा घाटोऽथ सारङ्गस्तोककश्चातकः समाः इति केषाञ्चन पक्षिणाम् उल्लेखः वर्तते। चातकः विशिष्टः पक्षी। तत्र रघुवंशेऽपि कालिदासः लिखितवान् अस्ति, धरणीपतितं तोयं चातकानां रुजाकरम् इति। चातकपक्षिणः यदि भूमौ विद्यमानम् अथवा भूमौ पतितं जलं पिबन्ति तर्हि ते रुग्णाः भवन्ति, तेन मरणमपि प्राप्नुवन्ति। अतः ते वर्षां प्रतीक्षन्ते इति संस्कृतसाहित्ये बहुधा वर्णितं वर्तते। यः कोऽपि यदि किमपि नितरां निरीक्षते तदा सः चातकपक्षी इव निरीक्षते, प्रतीक्षते इति वर्णनं बहुत्र वयं पश्यामः। अत्र कविः अम्भोदं पृच्छति, त्वम् एव चातकाधारः असि इति केषां न गोचरः। गोचरः इत्युक्ते प्रत्यक्षम् इत्यर्थः। गोचरा इन्द्रियार्थाश्च हृषीकं विषयेन्द्रियम्। इन्द्रियार्थाः नाम इन्द्रियाणां विषयाः, इन्द्रियैः ये ये गृह्यन्ते ते सर्वे गोचराः। विशेषतः दृष्टिपथे ये भवन्ति ते गोचराः भवन्ति। अत्र चातकाधारः अम्भोदः अस्ति। मेघः एव चातकानाम् आधारः। यतः वर्षाजलमेव ते पिबन्ति, वर्षाजलार्थमेव ते प्रतीक्षां कुर्वन्तः भवन्ति इति सर्वे जानन्ति। सर्वेषां गोचरः विषयः एषः। अतः केषां न गोचरः इति प्रश्नं करोति कविः। तन्नाम सर्वेषां गोचरः एषः विषयः इति स्पष्टम्। अतः सः मेघं पृच्छति,
अस्माकं कार्पण्योक्तिं प्रतीक्षसे किम्? कार्पण्योक्तिम्, उक्तिः नाम वचनं, व्याहार उक्तिर्लपितं भाषितं वचनं वचः। कृपणस्य भावः कार्पण्यम्। दीनः कृपण उच्यते, दीनः कृपण उच्यते इति काचित् उक्तिः वर्तते। अत्र कृपणः नाम दीनः इत्यर्थः, कार्पण्यं नाम दीनता। अस्माकं दीनोक्तिं, दीनं वचनं प्रतीक्षसे किम्? तस्य प्रतीक्षां करोति किम् इति अम्भोदं पृच्छति कविः। तन्नाम चातकाधारः त्वम् असि इति सर्वे जानन्ति, त्वमपि जानासि, तथापि किमर्थं चातकाः कार्पण्योक्तिं वदन्तु अनन्तरं वर्षां ददामि इति चिन्तयसि? किमर्थं स्वयं त्वमेव न ददासि जलम् इति कविः मेघं पृच्छति। अत्र वस्तुतः अप्रस्तुतप्रशंसालङ्कारः अस्ति। अम्भोदस्य वा चातकानां वा वर्णनं कवेः लक्ष्यं नास्ति। अत्र अम्भोदः नाम धनिकाः, येषां समीपे धनम् अस्ति, प्रभूतं धनं वर्तते, तैः दानं करणीयम्। केभ्यः दानं करणीयं? चातकसदृशेभ्यः याचकेभ्यः। परन्तु धनिकाः किं चिन्तयन्ति? याचकाः आगच्छन्तु, दीनं वचः वदन्तु, अनन्तरं दद्मः इति धनिकानां चिन्तनं। किमर्थं तथा करोषि इति कवेः प्रश्नः अस्ति। धनी अथवा धनिकः स्वयं यदि स्वस्य धनं ददाति, तेन याचकानां दीनता अपगच्छति। परन्तु धनिकः किं चिन्तयति? याचकः आगत्य याचनां करोतु, अनन्तरं ददामि इति। किमर्थम् एवम् इति कविः अत्र पृच्छति। तद् वस्तुतः प्रस्तुतं वर्तते। एतत् पद्यम् अनुष्टुप् छन्दसि वर्तते। पुनरेकवारम् एतस्य अन्वयं पश्यामः। अम्भोदवर त्वम् एव चातकाधारः असि इति केषां न गोचरः? अस्माकं कार्पण्योक्तिं प्रतीक्षसे किम्? एतत् पद्यम् आरम्भे डॉक्टर कृ गणपतिभट्ट महोदयाः गीतवन्तः। अनुसन्धानं महाबलभट्ट गोवा। धन्यवादः।